श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मन्वे प्राह मनुरीक्षा कविब्रवीत्। एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकालनेह महता योगो नष्टा परन्तप। स एवावयमयातेद्यं योक्ता प्रोक्ता पुरातना भक्तोऽसि मे सखा चेति अरस्तो हेत्यदुत्तमम्। अपरं भवतो जन्म परं जन्म विवस्वतः कथमेद्विजाना जानीया त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तपो। अजोऽपि सन्नव्ययात्मा भूतनामीश्वरोऽपि सन् प्रकृतिस्वामिधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्वक्त्या देह पुनर्जन्म मैति मामेति सोऽर्जुन। वितरागभयक्रोधा मन्मया मानुपाश्रितः बहो ज्ञानवतपसा पूता मद्भावमागतः। ये प्रयथा मा प्रपद्यन्ते तासस्तेव भजाम्यहं। मम वर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षतः कर्मणा सिद्धि यजन्ता इह देवता। क्षिप्रं हि मनुष्ये लोके सिद्धिर्भवति कर्मजः। चातुर्वर्ण्यमया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययं। न मा कर्माणि लिम्प्यन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानन्ति कर्मभिर्मत्सबध्यते। एवं ध्यात्मा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेय तस्मान्तं पूर्वे पूर्वतरकृतं। किं कर्म किम कर्मेति कवयोऽप्यत्र मोहितः। तते कर्म प्रवक्ष्यामि यज्वात्मा मोक्षते शुभास्। कर्मण्योऽपि बोध्यं च विकर्मणः अकर्मण्यस्य बोद्धव्या गहना कर्मणो गतिः। कर्मण्यकर्मयः पश्येद कर्माणि च कर्मयः। स बुद्धिमान् मनुष्येषु स युक्ता कृष्णकर्मकृत्। यस्य सर्वसमारम्भा कामसङ्कल्पवर्जिताः ज्ञानाद्विदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्ता कर्मफलासङ्ग नित्यतृप्तो निराश्रया। कर्मण्योऽभिप्रवृत्तोऽपि नैव किञ्चित् करोति स निराश्रितचित्तात्मा त्यक्तसर्वपरिग्रहः। शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धवसिद्धो च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञायचरतः कर्म सङ्गर्म विलीयते। ब्रह्मार्पण ब्रह्महवि ब्रह्माग्नो ब्रह्माणाहुतं ब्रह्मेव तेन गन्तव्य ब्रह्मकर्म समाधिना।
देवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्माज्ञावरे यज्ञनेवोपजुह्यति श्रोत्रादानीन्द्रियाण्यव्ये संयम्याग्निषु जुह्यति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्यति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयोगयोगाग्नो जुह्यति ज्ञानदीपिते दव्ययज्ञास्तोप्ययज्ञा योगयज्ञास्तथा परे साध्ययज्ञानयज्ञाश्च यत्या संशितव्रतः अपाने जुह्यति प्राणो प्राणोपान तथा परे प्राणापानगतिरुद्ध्वा प्राणापानपरायणा अपरेणीयतहारा प्राणान् प्राणेषु जुह्यति सर्वेपेते यदा विद्यो यज्ञशण्डितकल्मषा यज्ञशिष्टामृतभुजो याज्ञी ब्रह्म सनातनं नायं लोकेस्ततयज्ञस्य कृतो न कुरु सत्यम एवं बहुविज्ञा यज्ञा वितता ब्रह्मणो मुखे कर्मजान्विदितासन् सर्वाणेव ज्ञातविमोक्ष्यसे श्रेयान् द्रव्यमयाद्यं ज्ञाज्ञायाज्ञयज्ञः परन्तपं सर्वकामखिलं पार्थ ज्ञाने परिसमाप्यते तद्विदं प्रति प्राणेन परिप्रश्नेन सेवया उपदिशन्ति ते ज्ञानं ज्ञानिनः सत्त्वदर्शिनः यज्ञात्वान् मोहमेव यासन्ति पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदपि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव रुजनं सन्त्यरिष्यसि यथेधासि सम्मिद्धो ग्रीभसल्सात् कुरुते अर्जुन ज्ञानानि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्र विद्यते तस्वयं योगसंसिद्धि कालेनात्मविन्दति ज्ञानवाल्यवते ज्ञानं तत्परं संयतेन्द्रिया ज्ञानं लब्धा परा शान्तिमचरण्यगच्छति ज्ञानश्रद्धज्ञानस्य संशयात्मा विनश्यति ज्ञानलोकेऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तञ्च कर्माणि निबन्धन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृस्तं ज्ञानसिनात्मनः चिन्तेन संशयं योगमतिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः। हरये नमः। हरये नमः।